विष्णुसहस्रनाम। ॐ वासुदेवो महाविष्णुवर्मनो वासवो वसु बालचन्द्रनिभो बालो बालभद्र बालदिव बलिबन्धन कृतद्वावर्ण कवि वेदकर्ता वेदरूपो वेद्यो वेद परिलुप्तता वेदांग वेत्ता वेदितो बालाधरो बलार्दन अधिकारो वरिष्ठस्य वरुणो वरुणाधिप वीरः च बृहद्वीरो वन्दिता परमेश्वर आत्मा च परमात्मा च प्रतिगात्मा च व्यत्पर पद्मनाभ पद्मनिधि पद्महस्तो गदाधर परमभूतस्य पुरुषोत्तम ईश्वर पद्मजंघ पुंडरीक पद्ममालाधर प्रिय पद्माक्ष पद्मगर्भस्य पर्जन्य पद्मसंस्थिता अपारः परमार्थस्य पराणा च परः प्रभु पंडितः पंडितस्य पवित्रः पापमर्दकः शुद्धः प्रकाशरूपस्य पवित्रः परिरक्षकः पिपाशावर्जितः पाद्यः पुरुषः प्रकृतिस्तथा प्रधानं पृथ्वीपद्यं पद्मनाभं प्रियं प्रदा सर्वेश सर्वग्र सर्वसर्वदा सर्वदा सर्वसुर सर्वेश जगतो धाम सर्वदर्शी च सर्वभृता सर्वानुग्रहकृत्येव सर्वभूत हृदयशिष्टा सर्वपूज्यस्य सर्वाध्या सर्वदेव नमस्कृतः सर्वस्य जगतो मूलं शकलो निष्कलो नलः सर्वगोप्ता सर्वनिष्ठ सर्वकारणं कारणं सर्वध्येय सर्वमित्र सर्वदेव स्वरूप पृथक् सर्वाध्यक्ष सुराध्यक्ष सुरासुर नमस्कृतं तुष्टाना चाक्षुणा च सर्वदा घातोतकः सत्यपालस्य सन्नाभ सिद्धेश सिद्धवन्दिता सिद्धसाध्य सिद्धिसिद्धि साध्यसिद्धो हृदयस्वर शरणं जगतश्चैव श्रेयश्चैवमेव तथैव च शुभकृच्छोभनं सौम्यं सत्यं सत्यपराक्रमः सत्यस्तसङ्कल्पस्य सत्यवित सत्यदस्तता धर्मो धर्मी च कर्मी च सर्वकर्म विवर्जिता कर्मकर्ता च कर्म च क्रियाकारी तथैव च श्रीपतिनिर्पति श्रीमानं सर्वस्य पतिरूपर्जितः सदैवानं पतिश्चैव वृषीणां परिहृतः पतिहिरण्यगर्भस्य त्रिपुरान्तपतिस्तथा वसूना च पतिस्पायो वसूना पतिरेव च पतिराकण्डल्यस्य वरुणस्य पतिस्तथा वनस्पतीनां पतिरिनलस्य पतिस्तथा अनलस्य पतिश्चैव यमस्य पतिरेव च कुबेरस्य पतिश्चैव नक्षत्राणां पतिस्तथा औषधीनां पतिश्चैव वृक्षाणां च पतिस्तथा नगानां पतिरस्कस्य दशस्य पतिरेव च सुहृद च पतिश्चैव सूर्यपनिपाणां च पतिस्तथा गन्धर्वाणां पतिश्चैव असुनां पतिरुत्तमः पर्वतानां पतिश्चैव निम्नगानां पतिश्रुतः सुराणां च पतिश्रेष्ठ कपिलस्य पतिस्था दत्तानां च पतिश्चैव वृद्धः च पतिस्था मुनीनां च पतिश्चैव सूर्यस्य पतिरुत्तमः पतिश्चन्द्रमस्य श्रेष्ठं शुक्रस्य पतिरेव च ग्रहाणां च पतिश्चैव रक्षणां पतिस्तथा किन्नराणां पतिश्चैव द्विजानां पतिरुत्तमः सरितां च पतिश्चैव समुद्राणां पतिस्तथा सर्तां च पतिश्चैव भूतानां च पतिस्तथा वेतानां पतिश्चैव कुष्माण्डां पतिस्तथा पक्षिणां च पतिश्रेष्ठं पशूनां पतिरेव च महात्मा मङ्गलो मेयो मन्दरो मन्दरेश्वर मेरुमर्तप्राणं च माधवमलवर्जिता मालाधरो महादेवो महादेवेन पूजिता महाशान्तो महाभागो मधुसूदन एव च महावीर्यो महाप्राणो मार्कण्डेर्षिवन्दिता माययात्मया बद्धयो माययातु विवर्जिता मुनिस्तुतो मुनुस्मैत्रो महानासो महाहनु महाबाहुर्महार्दान्तो मरण्य विवर्जिता महावस्त्रो महात्मा च महाकायो महोदर महापादो महाग्रीवो महामानी महामना महागति महाकीर्ति महारूपो महासुरा मधुश्च माधवश्चैव महादेवो महेश्वर मखेज्यो मखिरूपी च माननीयो मखेश्वर महावातो महाभागो महेतशीष मानुष मानवश्च मनुष्यैव मानवा प्रियङ्कर मृगश्च मृगपूर्वश्च मृगाणां च पतिस्तथा बुद्धश्च पतिश्चैव बुद्धश्चैव बृहस्पते पतिस्तनश्चरश्चैव राहो केतो पतिस्तथा लक्ष्मणो लक्ष्मणश्चैव लम्बष्टोलतिस्तथा नानालङ्कारसंयुक्तो नानाचन्दनचर्चिता नानारसोज्ज्वलधृतो नानापुष्पशोभिता रामो रामपतिश्चैव सवार्या परमेश्वर रत्नो रत्नहर्त च रूपे रूपविवर्जितः महारूपो ग्रस्तरूप सौम्यरूपस्थैव च नीलमेघे शुद्धकालनेमि कालमेघे निवस्तथा धूमवर्ण पीतवर्ण नानरूपवर्णक विरूपो रूपश्चैव शुक्लवर्णस्थैव च सर्ववर्ण महायोगी यज्ञकृदेव च सुवर्णवर्णाश्चैव स्वर्णवर्णस्थैव च स्वर्णवर्णस्थैव च स्वर्णवर्णमेखला स्वर्णस्य पदार्थः च स्वर्णस्थैव च स्वर्णस्य प्रियश्चैव स्वर्णस्थैव च सुपर्णी च महापर्णी सुपर्ण्यस्य च कारणं वैतनेयस्थ्यायादि शिव कारणं महतस्यैव प्रधानस्य च कारणं बुद्धिना कारणं चैव कारणं मनसस्तथा कारणं चेतसश्चैव अहङ्कारस्य कारणं तुतानां कारणं तद्दुतः कारणं च विभावशो आकाशकारणं तद्दुतः पृथ्वी कारणं परम् अण्डस्य कारणं चैव प्रकृतेः कारणं तथा देहस्य कारणं चैव चक्षुषस्य कारणं तथा
कारणं श्रोत्रस्य कारणं ततो कारणं च त्वचस्तथा जीवाया कारणं च प्राणस्थैव च कारणं तस्यो कारणं तदुतः पाययो कारणं तथा वचस्य कारणं तदुतः पायस्य तु कारणम् इन्द्रस्य कारणं च कुबेरस्य च कारणं यमस्य कारणं च ईशानस्य च कारणं यक्षाणाकारणं च रक्षाणाकारणं निप्राणाकारणं श्रेष्ठं धर्मस्य तु कारणं जन्तूनाकारणं च वसूनाकारणं परम् मनुना कारणं चैव पक्षिणा कारणं परं मुनिना कारणं श्रेष्ठं योगिना कारणं परं सिद्धानां कारणं चैव यक्षाणां कारणं परं कारणं किन्नराणां गन्धर्वाणां च कारणं नदानां कारणं चैव नदीनां कारणं परं कारणं च समुद्राणां वृक्षाणां कारणं तथा कारणं विरुद्धाच्चैव लोकानां कारणं तथा पातालकारणं चैव देवानां कारणं तथा सर्पाणां कारणं चैव श्रेयसां कारणं तथा पशूनां कारणं चैव सर्वेषां कारणं तथा देहात्मा चेन्द्रियात्मा च देहात्मा च चेन्द्रियात्मा च महात्मा आत्मा बुद्धिस्तैव च मनसस्तथैव आत्मा च आत्मा च तथैव जागृतः स्वप्नस्थात्मा दहतात्मा प्रस्तता प्रधानात्मा परमात्मा च परात्मा च आकाशात्मा तथा पृथ्व्या परमात्मा च रसस्यात्मा तथैव च गन्धस्य परमात्मा च रूपस्यात्मा परमस्तथा शब्दात्मा च वागात्मा स्पर्शात्मा पुरुषतथा श्रोतात्मा च तत्त्वगात्मा च जीवात्मा परमस्तथा घ्राणात्मा च हस्तात्मा पद्मात्मा परमस्तथा इन्द्रियात् उपस्थस्य तथैव आत्मा पावात्मा परमस्तथा इन्द्रियात्मा च ब्रह्मात्मा रुद्रात्मा च मनुस्तथा दक्ष प्रजापतेरात्मा सत्यता परमस्तथा ईशातात्मा परमात्मा च रौद्रमोक्ष विद्यति यत्नवाक्षा च यत्नक्ष्मी खड्गीमुरान्तकः पुनर्शीलस्य यतीना च हितेरतः यतिरूपी च योगी च योगिधे हरिसिति संविमेध च कालस्य उष्मवर्ष च तिथिस्तथा संवत्सरो मोक्षकरो मोहप्रथम सुखस्तथा मोहकर्ता च दुष्टानां माण्ड्यो वाडव मुख संवर्ता कालकर्ता च गौतम भृगुअङ्गिरा अत्रि वसिष्ठपुलपुलस्य कुस्त एव च याज्ञवल्क्यो देवलस्य व्यासस्य पराशर धर्मदस्यो अङ्गयो गङ्गयो ऋषिकेशो बृहस्पतिः केशो क्लेशहन्ता च सुवर्णकर्णवर्जितः नारायणो महाभागो प्राणस्य पतिरेव च अपानस्य पतिश्चैव व्यानस्य पतिरेव च उदानस्य पतिश्रेष्ठं समानस्य पतिस्तथा शब्दस्य पतिश्रेष्ठं स्पर्शस्य पतिरेव च रूपाणां च प्रतिश्राद्धः खड्गपर्लिहायुधः चक्रपाणिकुण्डली च श्रीवत्सस्तैव च प्रकृते कौस्तुभस्त्रीव पीताम्बरधरः सुमुखो दुर्मुखश्चैव मुखेन तु विवर्जितः अनन्तोऽनन्तरूपश्च सुगुणसुरमन्दरः सुखबौलो विष्णुर्भार्जिष्णुर्सेदुधिस्तथा हिरण्यकश्यपोऽनिहन्त हिरण्याक्ष विमर्दकः निहन्त पूतनयाश्च भास्करानो विनाशने केतनधरणश्च मुष्टिकस्य विमर्दकः कंसदानवभेत्तचाचारुणस्य प्रमर्दकः अरिष्टस्य निहन्त च अक्रूरप्रिय एव च अक्रूरक्रूररूपश्च क्रूरप्रियवन्दितः भगवान् भानुसुतः भगवतः स्वयम् उद्धवदोषस्योद्योधोन् विचिन्ततः चक्रद्वैचञ्चलश्चैव चलाचलचल विवर्जितः अहङ्कारों पतिमस्युत्तं गगनं पृथ्वी जलं वायुषुधुस्तथा श्रोत्रं जीवा च घ्राणमेव च वाक्यप्रणदाजवनं पायुपस्थैव च शङ्करश्चैव सर्वदितः शान्तिशाली किन्नरः भक्तिप्रियस्तस्य भर्ता भक्तिमान् भक्तिवर्धनः भक्तिस्तुतो भक्तपरा कीर्तितः कीर्तिवर्धनः कीर्तिदीप्तिक्षमाकान्तिर्भक्तिर्चैव दयापरा दानदाता च कर्ता च देवदेव प्रियशुचि शुचिमानं सुखदो मोक्षं कर्मश्चाय सहस्रशीर्षा वैद्यश्च मोक्षद्वारं तथैव च प्रजाद्वारं सहस्राक्ष सहस्रकर्ता एव च शुक्रस्य सुक्रीटी च सुग्रीवोपस्तुम्भस्तथा प्रद्युम्नस्य निरुद्धस्य हयग्रीव शुकरा तस्य परशुरामस्य प्रह्लादो बलिरेव च धर्मश्चैव नित्यत्यो बुद्धमुक्तो शरीरभृते कर्दूषणहन्त च रावणस्य प्रमर्दकः सीतापतिश्च वर्धिर्जिष्णुभर्तश्च तथैव च कुम्भेन जिह्नहिन्दत च कुम्भकर्णप्रमर्दकः नरान्तकन्तश्चैव देवान्तकविनाशनः दुष्टानां सुरहिन्त च शम्बरशिस्तिस्तैव च नरकस्य निहन्त च त्रिशिष्यस्य विनाशनः यमलार्जुनभेत्ता च तपोहितकरस्तथा वाद्रितं चैव वाद्यं च बुद्धियो प्रवर्तत सारसार्प्रियशौरकालहिन्त निकृन्तः अगस्त्यो देवलस्य दार्धो नार्प्य प्राणयोपानस्तद्वयनुरजसत्त्वं तमसतः उदानस्य समानस्य भिजतभिषकतथा कूटस्य स्वच्छरूपस्य सर्वदेव विवर्जितः चक्षुश्रीयन्द्रश्च वागीन्द्रियविवर्जितः हस्तेन्द्रियविहीनस्य पादभ्य च विवर्जितः आयुपस्थ्यविहीनस्य महात्पात विवर्जितः प्रबोधेन विहीनस्य बुद्ध्यो च विवर्जितः चेतस विगतश्चैव प्राणेन च विवर्जितः अपानेन विहीनस्य वयनेन च विवर्जितः उदानेन विहीनस्य समानेन विवर्जितः आकाशेन विहीनस्य वायुना परिवर्जितः अग्निना च विहीनस्य उदकेन विवर्जितः पृथ्व्या च विहीनस्य शब्देन च विवर्जितः स्पर्शेन विहीनस्य सर्वरूप विवर्जितः रागेण
विगतश्चैव अगेन परिवर्जितः शोकेन रहितश्चैव वचसा परिवर्जितः रजो विवर्जितश्चैव विकारो षड्भिरेव च कामेन विवर्जितश्चैव क्रोधेन परिवर्जितः लोभेन विगतश्चैव दम्भेन च परिवर्जितः सूक्ष्मस्थैव सूक्ष्मस्य स्थूलतस्तथा विशारदो बालदा चक्षो सर्वज्ञ शोभकस्तथा प्रकृते चोभकश्चैव महता चोभकस्तथा उदान चोभकश्चैव बुद्धेश्च चोभकस्तथा इन्द्रियाण चोभकश्चैव विषयो चोभकस्तथा ब्रह्मण चोभकश्चैव इन्द्रियस्य चोभकस्तथा अगम्यश्च क्षुराध्यश्च श्रोत्रगम्यस्थैव च त्वचानुगम्य कूर्मश्च जिह्वानुग्राह्यस्थैव च घ्राणेन्द्रियामगवाचाग्राह्यस्थैव च अगम्यश्चैव पाणिभ्यां पादगम्यस्थैव च अग्राहो मनुष्यैव बुद्धयाग्राहो हतिस्तथा अहं बोध्यो तथा ग्राहो चेतसा ग्राह एव च शङ्खपाणिश्चायुश्च व्यायश्च गदापाणिस्थैव च शङ्खपाणि कृष्णस्य ज्ञानमूर्ति परन्तपः तपस्वी ज्ञानगम्योगी ज्ञानज्ञानिदेव च ज्ञेयश्च ज्ञानिनश्च ज्ञन्तिद्यन्तरूपकः भवो भवगारो भवकारो भवनो भवनाशनः गोविन्दो गोपतिर्गोपः सुख सर्वसु गोपी सुखप्रदं गोपालो गोगतिश्चैव गोमती गोधरस्तथा उपेन्द्रस्य निहर्षेण सरिष्य जनार्दन अरण्यो भेदभानुभेददीप्तिस्थैव च दामोदरश्च कालस्य कालस्य कालविवर्जितः त्रिसन्ध्यद्वारं प्रजाद्वारं विक्रमोदण्डहस्तस्य होदरण्डकीर्तिदण्डकृदृक् सामवेदस्तपायो सामरूपी च समागम सामवेदो हृदर्वस्य सुकृतिसुतरूपिणः अथर्ववेदस्यश्च अथर्वाश्चार्य एव च ऋग्रूपी चैव ऋग्वेदो ऋग्वेदसु प्रतिशतः यजुर्वेदो यजुर्वेद विदेकपात् बहुष्पाश्च सुपाश्चैव तथैव च सहस्रपात् चतुष्पाश्च द्विष्पाश्च स्मृतिन्यामो यमिबली संन्यास चैव संन्यासुराश्रम एव च ब्रह्मचारी गृहस्थवानप्रस्थभिक्षुकः ब्राह्मण क्षत्रियो वैश्य शूद्रवर्णस्थैव च शीलतः शीलसम्पन्नो दुःसलिपरिवर्जितः मोक्षधात्मा विशिष्टशूद्रो स्वत्वच पूजकः पूज्यवाक् च वाक्यं चैव वाचतु चैव तु वाचकः वेत्तव्याकरणं चैव वाक्यं चैव तु वाक्यविदः वाक्यगम्य तीर्थवासी तीर्थवितः तीर्थादिभूषाङ्करस्य निरुत्तमः तत्त्वधीतैवं प्रणवेश्च प्राणप्रबन्धिकः प्राणवें च लक्ष्य च गायत्री च गदाधर सालग्रामनिवासिनी च सलालग्राम चैव च जलासायी योगसायी शेषसायी कुशेशया महेर्भर्ता चकार च कारणं पृथ्वीधर प्रजापति शाश्वत काम्यं कामित विराटः सम्राट पूजा तथा स्वर्गो रथचन्द्र सारथी बलं धनिधनप्रदो धन्यो यादवान हिते रथा अर्जुनश्च बृहश्च अर्जुनो भीम एव च पराक्रमो दुर्विशिष्य सर्वशास्त्र विशारद सारस्वतो महाभीष्म परिजातः हस्तता अमृतस्य प्रदाता च क्षीरोदक्षिरमेव च इन्द्रियाचात्मकोप्ता गोवर्धनधस्तथा कंसनस्य नाशनो द्विन्तुब्धिस्तुतो हस्तिनाशनः सपि विशिष्टप्रसन्नं सर्वलोककर्तिनाशनं मुद्रकरश्चैव सर्वमुद्राविवर्जितः देहि देहिस्थैव चैव देहस्य च नियामकः श्रोत्रश्रोत्रेन्द्रियहन्त च श्रोत्रश्रवणं तथा त्वक्तिस्थस्पर्श च स्पर्शं तथा रूपद्रष्टा च चक्षुस्थो नियन्तचक्षुस्तथा दृश्यं चैव तु जिह्वासो रसज्ञनियामकः घ्राणस्थो घ्राणकृत घ्राणेन्द्रिय नियामकः वाक्स्थो वक्ता च वाक्यवचनं वाडनियामकः प्राणिस्थस्य शिल्पकृच्छो हस्तेर्यान् नियामकः पादव्यो गन्ता च गव्यं गमनं तथा नियंता पादव्यो पाद्यभग च विसर्गस्य यन्ता च ह्योपुरुषस्थ सुखं तथा उपस्थस्य नियन्ता च तदान्तकरस्थस्य च शत्रुघ्नकार्तवीर्यस्य दत्तात्रेयस्थैव च अलर्कस्य हितस्यैव कार्तवीर्यनिकृन्तमः कालनेमिर्महानेमिर्मेघो मेघपतिस्तथा अनन्तप्रदोनरूपी च महन्नो प्रवर्तका धूमकृदूमरूपश्च देवकीपुत्र उत्तमः देवकीनन्दनन्दयो रोहिण्यप्रिय एव च वसुदेवप्रियश्च वसुदेव वसुस्तथा दुन्दुभिर्हासरूपश्च पुष्पहासस्तैव च अट्टहास्यश्च सर्वाध्यश्च सरोचर अच्युतश्च सत्यश्च प्रियावरो रुक्मण्याश्च पतिश्च रुक्मण्या वल्लभस्तथा गोपीणा वल्लभस्तैव पुण्यश्लोको विसुतता विशाखपयोर्गृहो मुकुलबुद्धस्तथा राहुकेतो ग्राहो गजेन्द्रमुखमेखला ग्राहस्य विहिन्त च ग्रामी रक्षकस्तथा किन्नरश्चैव सिद्धस्य छन्दसोच्छन्द एव च विश्वरूपो विशालाक्षो दैत्यसूदन एव च अनन्तरूपो भूतश्च देवदानं संस्थितः सुसुप्तिस्थ स्थानं एव च जगतश्चैव जगतस्थानं जगति तथा स्वप्नस्थ स्वप्नवितः
स्वप्नस्थानं स्वप्नस्थैव च जाग्रत्स्वप्नसुषुप्तस्य विहीनो वै चतुर्थकः विज्ञानं वेदरूपं च जीवै तथा भुवनाधिपतिश्चैव भुवनियामकः पातालवासी पातालं सर्वजर्वनिवासनं परमानन्दरूपी च धर्माणां च प्रवर्तकः दुर्लभश्चैव प्राणायाम परमस्थः प्रत्याहारो धारकस्य प्रत्याहारकरस्तथा प्रभाकान्तिर्या हर्षि शुद्धि स्पष्ट सन्निभ आहार्याश्चैव गौरव सर्वसुचिर्भिष्टुता वष्टकारो वर्षस्वधा स्वाहागरितथा भक्तानन्द्य भोक्ता बौद्ध भविता तथा ज्ञानात्मचैव देवात्मा भू मा सर्वेश्वर सुरा नदी नंदी च नंदीसो भरत ऋतनाशन रूप चक्रपः श्रीपतिश्चैव अलिप्राण चक्रवर्ती नाम ईश्वरस्य सर्वदेवानादौरिकस्तथा पुष्करः पुष्कराध्यक्ष पुष्करदीप एव च भर्तो जनको जन्य सर्वकार विवर्जितः निराकारो निर्मितो निरान्तकः निराश्रयः इति नाम सहस्रते वृषभध्वजकीर्तितं देवस्य विष्णोरिशस्य सर्वपापो विनाशनं पठनं द्विजस्य विष्णुत्वं क्षत्रियोजयमाप्नुयात् वश्यो धनं सुखं शुद्रो विष्णु भक्ति समन्विता। सब्सक्राइब बाय।